अष्टचत्वारिंशः सर्गः। भर्तारं निहतं दृष्ट्वा लक्ष्मणं च महाबलं विललापभृशं सीता करुणं शोककर्षिता ऊचुर्लाक्षणिकाये मां पुत्रीं यविधवेति च से तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः यज्वनो महिषीं ये मामूचुः पत्नीं च सत्रिनः तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः वीरपार्थिवपत्नीनां ये विदुर्भर्तृ पूजितां तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः ऊचुः संश्रवणे ये मां द्विजाकार्तान्तिकाशुभां तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः इमानि खलु पद्मानि पादयोर्वै कुलस्त्रियः आधिराज्येभिषिच्यन्ते नरेन्द्रैपतिभिः सह वैधव्यां वैधव्यं यान्ति यैर्नार्यो लक्षणैर्भाग्यदुर्लभाः नात्मनस्तानि पश्यामि पश्यन्ति हतलक्षणा सत्यनामानि पद्माणि स्त्रीनामुक्तानि लक्षणैः तान्यद्य निहते रामे वितथानि भवन्ति मे केशा सूक्ष्मा समानीला भ्रुवौ च संहते मम वृत्ते चारो मके जंघे दन्ताश्चा विरला मम शंके नेत्रे करौ पादौ गुल्फा ऊरु समोचितौ अनुवृत्त नखा स्निग्धाः समाश्चांगुलयो मम स्तनौ च विरलौ पीनौ मामकौ मग्नचूचुकौ मग्नाचोत्सेधनीनाभिः पार्श्वोरस्कं च मे चितम् मम वर्णो मणिनिभो मृदुन्यङ्गरुहाणि च प्रतिष्ठितां द्वादशभिर्मामूचु शुभलक्षणां समग्रयवमच्छिद्रं पाणिपादं च वर्णवत् मन्दस्मितेत्येव च मां कन्यालाक्षणिका विदुः आधिराज्येऽभिषेको मे ब्राह्मणे पतिना सह कृतान्तकुशलैरुक्तं तत्सर्वं वितथीकृतं शोधयित्वा जनस्थानं प्रवृत्तिमुपलभ्य च तीर्त्वा सागरमक्षोभ्यं भ्रातरौ गोष्पदेहतौ ननु वारुणमाग्रेयम् ऐन्द्रं वायव्यमेव च अस्त्रं ब्रह्म शिरश्चैव राघवो प्रत्यपद्यत अदृश्यमाणे नरणे मायया वासवोपमौ मम नाथावनाथाय निहतो रामलक्ष्मणौ न हि दृष्टिपथं प्राप्य राघवस्य रणे रिपुः जीवन् प्रति निवर्तेत यद्यपि स्यान्मनोजवः न कालस्याति भारोऽस्ति कृतान्तश्च सुदुर्जयः
यत्र रामः सह भ्रात्रा शेते युधि निपातितः न शोचामि तथा रामं लक्ष्मणं च महारथं नात्मानं जननीं चापि यथाश्वश्रूं तपस्विनीं सा तु चिन्तयते नित्यं समाप्तव्रतमागतं कदा द्रक्ष्यामि सीतां च लक्ष्मणं च सराघवम् परिदेवयमानां तां राक्षसी त्रिजटाब्रवीत् मा विषादं कृथा देवी भर्तायं तव जीवति कारणानि च वक्ष्यामि महान्ते सदृशानि च यथेमौ जीवतो देवी भ्रातरो रामलक्ष्मणौ न हि कोपपरीतानि हर्षमर्युत्सुकानि च भवन्ते युधि योधानां मुखानि निहते पतौ इदं विमानं वैदेही पुष्पकं नाम नामतः दिव्यं त्वां धारयन्नेदं यद्येतो गतजीवितौ हतवीरप्रधाना हि गतोत्साहनिरुद्यमा सेना भ्रमति सङ्ख्येषु हतकर्णेव नौर्जले इयं पुनरसम्भ्रान्ता निरुद्विग्ना तपस्विनी सेना रक्षति काकुस्थौ मया प्रीत्या निवेदितौ सा त्वं भव सुविश्रब्धा अनुमानै सुखोदयैः अहतौ पश्य काकुस्थौ स्नेहादेतद्ब्रवीमि ते अनृतं नोक्तपूर्वं मे न च वक्ष्यामि मैथिली चारित्रसुखशीलत्वात् प्रविष्टासि मनो मम नेमौ शक्यो रणे जेतुं सेन्द्रैरपि सुरासुरैः तादृशं दर्शनं दृष्ट्वा मया चोदीरितं तव इदं तु सुमहच्चित्रं शरैः पश्यस्व मैथिली विसंज्ञोपतितावेतौ नैव लक्ष्मीर्विमुञ्चति प्रायेण गतसत्त्वानां पुरुषाणां गतायुषां दृश्यमाणेषु वक्त्रेषु परं भवति वैकृतं त्यज शोकं च दुःखं च मोहं च जनकात्मजे रामलक्ष्मणयोरर्थे नाद्य शक्यमजीवितुं श्रुत्वा तु वचनं तस्याः सीतासुरसुतोपमा कृताञ्जलिरुवाचे माम् एवमस्त्विति मैथिली विमानं पुष्पकं तत्तु सन्निवर्त्य मनोजवं दीना त्रिजटया सीता लङ्कामेव प्रवेशिता ततस्त्रिजटया सार्धं पुष्पकादवरुह्यसा अशोकवणिकामेव राक्षसीभिः प्रवेशिता प्रविश्य सीता बहुवृक्षखण्डां तां राक्षसेन्द्रस्य विहारभूमिं सम्प्रेक्ष्य सञ्चिन्त्य च राजपुत्रो परं विषादं समुपाजगाम इत्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये युद्धकाण्डे अष्टचत्वारिंशः सर्गः।